नमो नमः। एकं चिन्तनम् अस्ति कहावत् रत्नकारे इत्यत्र त्यक्तवस्तुनः का चिन्ता। यत् वस्तु एव त्यक्तम् अस्ति, परित्यक्तम् अस्ति, कया एव त्याज्यम् अस्ति, केन अपि त्याज्यम् अस्ति, त्याज्यस्य वस्तुनः विषये पुनः चिन्ता करणम् उत्तमं नास्ति। यत् वस्तु त्याज्यम् अस्ति, परित्यक्तम् अस्ति, मनसा एव किमपि कारणं यदपि भवतु, तस्य वस्तुनः विषये पुनः कीदृशी चिन्ता। यदि मनुष्येण किमपि वस्तु त्यक्तम् अस्ति, तत् वस्तु तदा तेन तया एव चिन्तितम् अस्ति यत् एतद् वस्तु मम कृते न तु एव उपयोगी अस्ति, तस्मात् तेन त्यक्तम्। अतः पश्चादेव परवर्ती समये महिलया भवतु, पुरुषेण भवतु, छात्रेण भवतु, छात्रा भवतु, अथवा चिन्ता न एव करणीया। वस्तु त्यक्तं नाम मनसः तत् वस्तु एव बहिर्गतं भवेत्, पुनः तस्मिन् विषये चिन्ता करणम् अनुचितं वर्तते इति अत्र कथितमस्ति। अस्तु, नमो नमः।